इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। अद्य प्रधानमन्त्री नरेन्द्रमोदी रक्षामन्त्रिणा राजनाथसिंहेन सह नवदिल्ल्याः स्वनिवासस्थाने पहलगामातङ्क्याक्रमणं निध्याय उपवेशनं विहितवान्। जम्मूकश्मीर विधानसभया अद्य सद्य एव पहलगामे दुरापादितस्य आतङ्क्याक्रमणस्य दृढतया निन्दां कुर्वत्या एकः प्रस्तावः पारितः। 26 संख्यकानां राफेल इत्येतेषां योद्धृविमानानां क्रयणार्थं फ्रांसदेशेन सह रक्षासन्धिपत्रं भारतेन हस्ताक्षरितम्। भारतेन पहलगामातङ्क्याक्रमणस्य पृष्ठभूमौ भारतस्य विरुद्धं दुष्प्रचारस्य प्रसारणेन 16 पाकिस्ताने विकसिताः यूट्यूब वाहिन्यः प्रतिबन्धिताः। आतङ्क्याक्रमणस्य विषये BBC इत्येतस्य वार्तायाः विषये अपि प्रशासनेन आक्षेपः उत्थापितः। अपि च IPL इत्येतस्यां 20-20 क्रिकेट मालिकायाम् अद्य जयपुरे राजस्थान रॉयल्स दलं गुजरात टाइटन्स दलेन सह क्रीडिष्यति। अथ वार्ताः विस्तरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपतिभवने प्रथमे नागरिकालंकरण समारोहे पद्मपुरस्कारान् प्रददाति। गणतन्त्रदिवसस्य अस्मिन् वर्षे पूर्वसन्ध्यायां प्रशासनेन 39,100 संख्यकाः पद्मपुरस्काराः समुद्घोषिताः। येषु 7 पद्मविभूषणानि, 19 पद्मभूषणानि, 13,100 पद्मश्री सम्मानानि सम्मिलितानि सन्तीति। अद्य प्रधानमन्त्री नरेन्द्रमोदी रक्षामन्त्रिणा राजनाथसिंहेन सह नवदिल्ल्याः स्वनिवासस्थाने उपवेशनं विहितवान्। प्रायशः 40 निमेषपर्यन्तं यावत् प्रचलितेऽस्मिन् उपवेशने पहलगामातङ्क्याक्रमणम् आलक्ष्य कार्याचरणेषु चर्चा जाता। ह्यः रक्षाप्रमुखेण जनरल अनिल चौहानेन श्रीसिंहेन सह मेलनम् अकरोत्। जम्मूकश्मीर विधानसभया अद्य सद्य एव पहलगामे दुरापादितस्य आतङ्क्याक्रमणस्य दृढतया निन्दां कुर्वत्या एकः प्रस्तावः पारितः। प्रस्तावेतस्मिन् आक्रमणं जघन्यं, बर्बरम्, अमानवीयं चेति उक्तम्। होरात्रयं यावत् दीर्घकालिक विमर्शानन्तरं सदनेन सर्वसम्मत्या एषः प्रस्तावः स्वीकृतः। प्रस्तावे उक्तं यत् एतादृशम् आतङ्क्याक्रमणं कश्मीरलोकाचारस्य, संविधानस्य मूल्यानां एकतायाः, शान्तेः, सौहार्दस्य च भावनायां प्रत्यक्षतया आक्रमणं करोतीति। गतसप्ताहे घटनायां मृतान् जनान् प्रति श्रद्धाञ्जलिम् अर्पयितुं सदस्यैः 2 निमेषात्मकं मौनधारणं कृतम्। समारब्धायाः विधानसभायाः विशिष्टे सत्रे उपमुख्यमन्त्रिणा सुरेन्द्र चौधरिणा एषः प्रस्तावः प्रस्तावितः। उपमुख्यमन्त्री उक्तवान् यत् अप्रैल 22 दिनाङ्के पहलगामे निर्दोष नागरिकाणाम् उपरि कृतस्य बर्बरा अमानवीय आक्रमणस्य विषये सदनेन गहनाघातः, पीडाः च प्रकटिताः। प्रस्तावम् उद्धृत्य श्रीचौधरी अवदत् यत् एतादृशानि आतङ्क्याक्रमणानि कश्मीरलोकाचारेषु, अस्माकं संविधाने निहितेषु मूल्येषु, एकतायां, शान्तौ, सौहार्दपूर्णे भावनायां च प्रत्यक्षाक्रमणमस्ति। यद्धि चिरकालादेव जम्मूकश्मीरस्य अस्माकं राष्ट्राय च वैशिष्ट्यं वर्तते। विधानसभया घटनायाः एकदिनानन्तरं सुरक्षासम्बद्ध मन्त्रिमण्डल समितेः उपवेशनानन्तरं केन्द्रेण घोषितानां कूटनीतिकोपायानां समर्थनमपि प्रकटितम्। 26 संख्यकानां राफेल इत्येतेषां योद्धृविमानानां क्रयणार्थं फ्रांसदेशेन सह रक्षासन्धिपत्रं भारतेन हस्ताक्षरितम्। रक्षामन्त्रालयस्य, फ्रेंच सर्वकारस्य च अधिकारिणाम् उपस्थितौ नवदिल्ल्याम् एतस्मिन् अन्तासर्वकारीय सन्धिपत्रे रक्षामन्त्रिणा राजनाथसिंहेन फ्रांसदेशस्य च सशस्त्रबलमन्त्रिणा सेबेस्टियन लेकॉर्नु इत्यनेन नवदिल्ल्यां हस्ताक्षरं कृतम्। 26 राफेल मरीनजेट इत्येतेषु विमानेषु 22 एकासनयुक्तानि, 4 च 2 आसनयुक्तानि च भविष्यन्ति। एतानि भारतीय नौसेनायाः आवश्यकतानुगुणानि, परिकल्पितानि, निर्मितानि च भविष्यन्ति।
राफेल मरीन इत्येतस्य समावेशनेन नौसेनायाः शक्तिः बहुगुणिता वर्धिता तथा च एतानि योद्धृविमानानि आईएनएस विक्रमादित्य, आईएनएस विक्रांत इत्यादिषु विमानवाहकेषु नियोजितानि भविष्यन्ति। राफेल इति विमानम् उन्नतशस्त्रव्यवस्थया क्षिपण्या च सुसज्जितं भविष्यति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। साम्प्रतिके एव समये पहलगामातङ्क्याक्रमणस्य पृष्ठभूमौ भारतस्य विरुद्धं दुष्प्रचारस्य प्रसारणेन डॉन न्यूज, समा टीवी, आर्य न्यूज, जियो न्यूज इत्यादयः पाकिस्ताने विकसिताः 16 यूट्यूब वाहिन्यः भारतेन प्रतिबन्धिताः। एताः यूट्यूब वाहिन्यः भारतस्य तस्य सेनायाः सुरक्षाभिकरणानां च विरुद्धम् उद्दीपक साम्प्रदायिक संवेदनशील सामग्र्यः असत्य भ्रामक कथनानि च प्रसारयन्ति इति कारणात् प्रतिबन्धिताः सन्ति। प्रतिबन्धितेषु वाहिनीषु 63 अधिकाः दर्शकाः सन्ति। पहलगामातङ्क्याक्रमणस्य विषये बीबीसी इत्येतस्य वार्तायाः विषये अपि प्रशासनेन आक्षेपः उत्थापितः तथा च भारतस्य बीबीसी प्रमुखाय देशस्य प्रबलभावनाः अपि सूचिताः। विदेशमन्त्रालयः बीबीसी इत्येतस्य वार्तालापस्य अपि निरीक्षणं करिष्यति। प्राकृतिकेन्धन मन्त्री हरदीप सिंह पुरी तथा च दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता इत्येषा अद्य नवदिल्ल्याः त्यागराज प्राङ्गणे आयुष्मान् भारत प्रधानमन्त्री वयवन्दना योजनां शुभारम्भितवन्तौ। उभाभ्यां लाभार्थिभ्यः वयवन्दना प्रपत्राणि अपि वितरितानि। कार्यक्रमं सम्बोधयन् श्री पुरी निगदितवान् यत् राशिरहित सुविधा अस्याः उद्घाटितायाः योजनायाः सकारात्मिकी विशिष्टता वर्तते, या हि अन्यासु कास्वपि स्वास्थ्य योजनासु उपलब्धा नैव विद्यते। मोदी जी के गाइडेंस और मार्गदर्शन में भारत 2047 तक विकसित देश नहीं बनेगा, पर दिल्ली विल आल्सो बी अ विकसित दिल्ली एंड अ मॉडल फॉर अदर कैपिटल सिटीज इन द वर्ल्ड। मुझे तो बहुत गर्व होता है क्योंकि मेरी पैदाश दिल्ली में हुई। सही माने में कोई शहर है जिसमें कल्चर, हिस्ट्री और जो मॉडर्न फैसिलिटीज आप देखिए, रीबिल्डिंग क्या हो रही है, नया पार्लियामेंट, सेंट्रल विस्टा, भारत मंडपम, टूरिज्म, और मुझे बहुत खुशी है कि आपकी और आपकी टीम का ये सौभाग्य है कि आप इसको और आगे बढ़ाएंगे। अत्रावसरे प्रवदन्ती दिल्ल्याः मुख्यमन्त्री रेखा गुप्ता प्रत्यपादयत् यत् दिल्ली प्रशासनम् अनया योजनया राष्ट्रिय राजधान्याः वरिष्ठ नागरिकान् सम्मानयति। इसमें कोई डिफरेंशिएशन नहीं है, अमीर हो गरीब हो, कोई भी इनकम का सोर्स है या नहीं है, किसी भी जाति धर्म के हैं, महिला पुरुष, हर एक व्यक्ति जो 70 साल से ऊपर की उम्र का है उसको इसका लाभ मिलेगा। ये इस योजना की खूबसूरती है। केवल 2 चीजें चाहिए, एक आप दिल्ली के निवासी हो और दूसरा आपके पास आधार कार्ड हो। मुम्बई आतंकीयाक्रमणस्य प्रमुखः योजनाकर्ता तहव्वुर हुसैन राणा इत्येषः अमेरिकादेशात् प्रत्यर्पितः आसीत्। सः अद्य राष्ट्रियान्वेषणाभिकरणस्य न्यायालये उपस्थापितः। न्यायालयेन राणा इत्येतस्य NIA इत्येतस्य अभिरक्षा 12 दिनानि यावत् विस्तारिता। सः 18 दिवसानां NIA प्रतिपेषणस्य समाप्तेः अनन्तरम् अयं विकासः जातः। पञ्जाबारक्षिबलेन राज्येऽस्मिन् सर्वान् मादकपदार्थव्यापारिणः निगडयितुं मई मासस्य 31 दिनाङ्कं यावत् समयसीमा प्रकल्पितास्ति। अपि च मार्च मासस्य 1 दिनाङ्कात् समारब्ध्यस्य युद्धनशीया विरुद्ध इत्याख्यस्य अभियानस्य अन्तर्गतं व्यसनमुक्त राज्यं निर्मातुं सर्वान् जनपदारक्षिप्रमुखान् समयावधिं पूरयितुं कठोरां कार्ययोजनां च प्रकल्पयितुं निर्देशो अपि प्रख्यापितः। IPL इत्येतस्यां क्रिकेट प्रतिस्पर्धा मालिकायाम् अद्य सायंकाले जयपुरे सवाई मानसिंह क्रिकेट क्रीडाङ्गणे राजस्थान रॉयल्स दलेन गुजरात टाइटेंस दलेन सह क्रीडिष्यते। एषा प्रतिस्पर्धा 7:30 समारप्स्यते। इति वार्ताः।